मित्रांनो, शालिनी भक्तिसागरमध्ये तुमचे मनपूर्वक स्वागत आहे। तर मित्रांनो, आज आपण या व्हिडिओच्या माध्यमाने ऐकणार आहोत नवरात्रीच्या सातव्या माळेला कोणता मंत्र जप करावा, याच्याने काय होते। तर नवरात्रीचा हा सातवा दिवस देशभरामध्ये उत्सव जल्लोषात आहे। आज देवीची सातवी माळ आहे, याला महासप्तमी असंही म्हणतात। त्यानुसार आज देवी दुर्गाच्या सातव्या रूपाची म्हणजेच देवी कालरात्रीची पूजा केली जाते। देवी कालरात्रीला असुरी शक्तीचा नाश करणारी देवी मानली जाते। जर असुरी शक्ती असेल, आजूबाजू या घरात सतत भांडणं होत असतील, नजर दोषापासून मुक्ती मिळवण्यासाठी कालदोषापासून आणि ग्रह कलेशपासून आणि मृत्यूकालपासून सुटका होण्यासाठी देवी कालरात्रीच्या या मंत्राचा जप 1000 वेळा श्रवण करा, म्हणजे सर्व संकटांचा नाश होईल, असुरी शक्तीचा नाश होईल, कालदोषापासून, ग्रहदोषापासून, नजरदोषापासून आणि मृत्यूकालपासून सुटका होईल। तर आपण त्या कालरात्रीच्या मंत्राला सुरुवात करूया। त्या अगोदर छोटीशी आपण माहिती घेऊया कालरात्रीच्या देवीची। देवी कालरात्रीचे रूप नवरात्रीच्या सातव्या दिवशी म्हणजेच महासप्तमीच्या दिवशी देवी कालरात्रीची पूजा केली जाते। शुंभ निशुंभाचा नाश करण्यासाठी दुर्गा मातेने कालरात्रीचे रूप धारण केले होते असे मानले जाते। मातेचे रूप कालिका म्हणजेच कालिका काळ्या रंगाची असून केस सर्व दिशांना पसरलेले आहेत। मातेचा रंग तिच्या नावाच्या घनदाट अंधारासारखा काळा आहे। तिला 3 डोळे आहेत आणि केस मोकळे आहेत। देवी कालरात्रीच्या गळ्यात माळ आहे, तलवार आणि काटे ही त्यांची शस्त्रे आहेत। गाढवावर स्वार होणाऱ्या कालरात्रीला शुभंकारी असे सुद्धा म्हणतात। देवी कालरात्रीच्या पूजेमध्ये निळ्या रंगाचे कपडे परिधान करतात। कालरात्री देवीला कुंकू टिळा लावतात, जास्वंदाची फुले अर्पण करतात। गूळ हा कालरात्री देवीचा आवडता नैवेद्य मानला जातो। क्लीम एम श्रीम क्लीम कालिकाय नमः, जितका शक्य असेल तितका ओम फट शत्रुयेन संगय घटाय ओमचा जप करावा। या पद्धतीने देवी कालरात्रीची पूजा केल्याने भक्ताच्या अनिष्टेपासून संरक्षण होते असे मानले जाते। तर आपण आज जाणून घेऊया कालिका माताचा कालरात्रीचा 1008 वेळा मंत्र जाप, अखंड मंत्र जाप। श्री गणेशाय नमो नमः। वक्रतुंड महाकाय सूर्यकोटि समप्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। कालरात्री देवीला मालपुळ्याचा नैवेद्य दाखवावा, दूध साखर नाहीतर गुळाचा नैवेद्य दाखवावा। मंत्र ओम ऐं ह्रीं क्लीं चामुंडाय उच्चे, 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 ओम कालरात्री दैवे नमः, ओम ऐं ह्रीं क्लीं चामुंडाय उच्चे, ओम कालरात्री दैवे नमः, ओम ऐं ह्रीं क्लीं चामुंडाय उच्चे, ओम कालरात्री दैवे नमः, ओम ऐं ह्रीं क्लीं चामुंडाय उच्चे, ओम कालरात्री दैवे नमः, ओम ऐं ह्रीं क्लीं चामुंडाय उच्चे, ओम कालरात्री दैवे नमः, ओम ऐं ह्रीं क्लीं चामुंडाय उच्चे, ओम कालरात्री दैवे नमः, ओम ऐं ह्रीं क्लीं चामुंडाय उच्चे, ओम कालरात्री दैवे नमः, ओम ऐं ह्रीं क्लीं चामुंडाय उच्चे, ओम कालरात्री दैवे नमः, ओम ऐं ह्रीं क्लीं चामुंडाय उच्चे, ओम कालरात्री दैवे नमः, ओम ऐं ह्रीं क्लीं चामुंडाय उच्चे, ओम कालरात्री दैवे नमः, ओम ऐं ह्रीं क्लीं चामुंडाय उच्चे, ओम कालरात्री दैवे नमः, ओम ऐं ह्रीं क्लीं चामुंडाय उच्चे, ओम कालरात्री दैवे नमः, ओम ऐं ह्रीं क्लीं चामुंडाय उच्चे, ओम कालरात्री दैवे नमः, ओम ऐं ह्रीं क्लीं चामुंडाय उच्चे, ओम कालरात्री दैवे नमः, ओम ऐं ह्रीं क्लीं चामुंडाय उच्चे, ओम कालरात्री दैवे नमः, ओम ऐं ह्रीं क्लीं चामुंडाय उच्चे, ओम कालरात्री दैवे नमः, ओम ऐं ह्रीं क्लीं चामुंडाय उच्चे, ओम कालरात्री दैवे नमः, ओम ऐं ह्रीं क्लीं चामुंडाय उच्चे, ओम कालरात्री दैवे नमः, ओम ऐं ह्रीं क्लीं चामुंडाय उच्चे, ओम कालरात्री दैवे नमः। ॐ ऐं ह्रीं क्लीं चामुण्डाय उच्चे। ॐ कालरात्री दैवे नमः। ॐ ऐं ह्रीं क्लीं चामुण्डाय उच्चे। ॐ कालरात्री दैवे नमः। ॐ ऐं ह्रीं क्लीं चामुण्डाय उच्चे। ॐ कालरात्री दैवे नमः। ॐ ऐं ह्रीं क्लीं चामुण्डाय उच्चे। ॐ कालरात्री दैवे नमः। ॐ ऐं ह्रीं क्लीं चामुण्डाय उच्चे। ॐ कालरात्री दैवे नमः। ॐ ऐं ह्रीं क्लीं चामुण्डाय उच्चे। ॐ कालरात्री दैवे नमः। ॐ ऐं ह्रीं क्लीं चामुण्डाय उच्चे। ॐ कालरात्री दैवे नमः। ॐ ऐं ह्रीं क्लीं चामुण्डाय उच्चे। ॐ कालरात्री दैवे नमः। ॐ ऐं ह्रीं क्लीं चामुण्डाय उच्चे। ॐ कालरात्री दैवे नमः। ॐ ऐं ह्रीं क्लीं चामुण्डाय उच्चे। ॐ कालरात्री दैवे नमः। ॐ ऐं ह्रीं क्लीं चामुण्डाय उच्चे। ॐ कालरात्री दैवे नमः। ॐ ऐं ह्रीं क्लीं चामुण्डाय उच्चे। ॐ कालरात्री दैवे नमः। ॐ ऐं ह्रीं क्लीं चामुण्डाय उच्चे। ॐ कालरात्री दैवे नमः। ॐ ऐं ह्रीं क्लीं चामुण्डाय उच्चे। ॐ कालरात्री दैवे नमः। ॐ ऐं ह्रीं क्लीं चामुण्डाय उच्चे। ॐ कालरात्री दैवे नमः। ॐ ऐं ह्रीं क्लीं चामुण्डाय उच्चे। ॐ कालरात्री दैवे नमः। ॐ ऐं ह्रीं क्लीं चामुण्डाय उच्चे। ॐ कालरात्री दैवे नमः। ॐ ऐं ह्रीं क्लीं चामुण्डाय उच्चे। ॐ कालरात्री दैवे नमः। ॐ ऐं ह्रीं क्लीं चामुण्डाय उच्चे। ॐ कालरात्री दैवे नमः। ॐ ऐं ह्रीं क्लीं चामुण्डाय उच्चे। ॐ कालरात्री दैवे नमः। ॐ ऐं ह्रीं क्लीं चामुण्डाय उच्चे। ॐ कालरात्री दैवे नमः। ॐ ऐं ह्रीं क्लीं चामुण्डाय उच्चे। ॐ कालरात्री दैवे नमः। ॐ ऐं ह्रीं क्लीं चामुण्डाय उच्चे। ॐ कालरात्री दैवे नमः। ॐ ऐं ह्रीं क्लीं चामुण्डाय उच्चे। ॐ कालरात्री दैवे नमः। ॐ ऐं ह्रीं क्लीं चामुण्डाय उच्चे। ॐ कालरात्री दैवे नमः। ॐ ऐं ह्रीं क्लीं चामुण्डाय उच्चे। ॐ कालरात्री दैवे नमः। ॐ ऐं ह्रीं क्लीं चामुण्डाय उच्चे। ॐ कालरात्री दैवे नमः। ॐ ऐं ह्रीं क्लीं चामुण्डाय उच्चे। ॐ कालरात्री दैवे नमः। ॐ ऐं ह्रीं क्लीं चामुण्डाय उच्चे। ॐ कालरात्री दैवे नमः। ॐ ऐं ह्रीं क्लीं चामुण्डाय उच्चे। ॐ कालरात्री दैवे नमः। ॐ ऐं ह्रीं क्लीं चामुण्डाय उच्चे। ॐ कालरात्री दैवे नमः। ॐ ऐं ह्रीं क्लीं चामुण्डाय उच्चे। ॐ कालरात्री दैवे नमः। ॐ ऐं ह्रीं क्लीं चामुण्डाय उच्चे। ॐ कालरात्री दैवे नमः। ॐ ऐं ह्रीं क्लीं चामुण्डाय उच्चे। ॐ कालरात्री दैवे नमः। ॐ ऐं ह्रीं क्लीं चामुण्डाय उच्चे। ॐ कालरात्री दैवे नमः। ॐ ऐं ह्रीं क्लीं चामुण्डाय उच्चे। ॐ कालरात्री दैवे नमः। ॐ ऐं ह्रीं क्लीं चामुण्डाय उच्चे। ॐ कालरात्री दैवे नमः। ॐ ऐं ह्रीं क्लीं चामुण्डाय उच्चे। ॐ कालरात्री दैवे नमः। ॐ ऐं ह्रीं क्लीं चामुण्डाय उच्चे। ॐ कालरात्री दैवे नमः। ॐ ऐं ह्रीं क्लीं चामुण्डाय उच्चे। ॐ कालरात्री दैवे नमः। ॐ ऐं ह्रीं क्लीं चामुण्डाय उच्चे। ॐ कालरात्री दैवे नमः। ॐ ऐं ह्रीं क्लीं चामुण्डाय उच्चे। ॐ कालरात्री दैवे नमः। ॐ ऐं ह्रीं क्लीं चामुण्डाय उच्चे। ॐ कालरात्री दैवे नमः। ॐ ऐं ह्रीं क्लीं चामुण्डाय उच्चे। ॐ कालरात्री दैवे नमः। ॐ ऐं ह्रीं क्लीं चामुण्डाय उच्चे। ॐ कालरात्री दैवे नमः। ॐ ऐं ह्रीं क्लीं चामुण्डाय उच्चे। ॐ कालरात्रि दैवे नमः। ॐ ऐं ह्रीं क्लीं चामुण्डाय उच्चे। ॐ कालरात्रि दैवे नमः। ॐ ऐं ह्रीं क्लीं चामुण्डाय उच्चे। ॐ कालरात्रि दैवे नमः। ॐ ऐं ह्रीं क्लीं चामुण्डाय उच्चे। ॐ कालरात्रि दैवे नमः। ॐ ऐं ह्रीं क्लीं चामुण्डाय उच्चे। ॐ कालरात्रि दैवे नमः। ॐ ऐं ह्रीं क्लीं चामुण्डाय उच्चे। ॐ कालरात्रि दैवे नमः। ॐ ऐं ह्रीं क्लीं चामुण्डाय उच्चे। ॐ कालरात्रि दैवे नमः। ॐ ऐं ह्रीं क्लीं चामुण्डाय उच्चे। ॐ कालरात्रि दैवे नमः। ॐ ऐं ह्रीं क्लीं चामुण्डाय उच्चे। ॐ कालरात्रि दैवे नमः। ॐ ऐं ह्रीं क्लीं चामुण्डाय उच्चे। ॐ कालरात्रि दैवे नमः। ॐ ऐं ह्रीं क्लीं चामुण्डाय उच्चे। ॐ कालरात्रि दैवे नमः। ॐ ऐं ह्रीं क्लीं चामुण्डाय उच्चे। ॐ कालरात्रि दैवे नमः। ॐ ऐं ह्रीं क्लीं चामुण्डाय उच्चे। ॐ कालरात्रि दैवे नमः। ॐ ऐं ह्रीं क्लीं चामुण्डाय उच्चे। ॐ कालरात्रि दैवे नमः। ॐ ऐं ह्रीं क्लीं चामुण्डाय उच्चे। ॐ कालरात्रि दैवे नमः। ॐ ऐं ह्रीं क्लीं चामुण्डाय उच्चे। ॐ कालरात्रि दैवे नमः। ॐ ऐं ह्रीं क्लीं चामुण्डाय उच्चे। ॐ कालरात्रि दैवे नमः। ॐ ऐं ह्रीं क्लीं चामुण्डाय उच्चे। ॐ कालरात्रि दैवे नमः। ॐ ऐं ह्रीं क्लीं चामुण्डाय उच्चे। ॐ कालरात्रि दैवे नमः। ॐ ऐं ह्रीं क्लीं चामुण्डाय उच्चे। ॐ कालरात्रि दैवे नमः। ॐ ऐं ह्रीं क्लीं चामुण्डाय उच्चे। ॐ कालरात्रि दैवे नमः। ॐ ऐं ह्रीं क्लीं चामुण्डाय उच्चे। ॐ कालरात्रि दैवे नमः। ॐ ऐं ह्रीं क्लीं चामुण्डाय उच्चे। ॐ कालरात्रि दैवे नमः। ॐ ऐं ह्रीं क्लीं चामुण्डाय उच्चे। ॐ कालरात्रि दैवे नमः। ॐ ऐं ह्रीं क्लीं चामुण्डाय उच्चे। ॐ कालरात्रि दैवे नमः। ॐ ऐं ह्रीं क्लीं चामुण्डाय उच्चे। ॐ कालरात्रि दैवे नमः। ॐ ऐं ह्रीं क्लीं चामुण्डाय उच्चे। ॐ कालरात्रि दैवे नमः। ॐ ऐं ह्रीं क्लीं चामुण्डाय उच्चे। ॐ कालरात्रि दैवे नमः। ॐ ऐं ह्रीं क्लीं चामुण्डाय उच्चे। ॐ कालरात्रि दैवे नमः। ॐ ऐं ह्रीं क्लीं चामुण्डाय उच्चे। ॐ कालरात्रि दैवे नमः। ॐ ऐं ह्रीं क्लीं चामुण्डाय उच्चे। ॐ कालरात्रि दैवे नमः। ॐ ऐं ह्रीं क्लीं चामुण्डाय उच्चे। ॐ कालरात्रि दैवे नमः। ॐ ऐं ह्रीं क्लीं चामुण्डाय उच्चे। ॐ कालरात्रि दैवे नमः। ॐ ऐं ह्रीं क्लीं चामुण्डाय उच्चे। ॐ कालरात्रि दैवे नमः। ॐ ऐं ह्रीं क्लीं चामुण्डाय उच्चे। ॐ कालरात्रि दैवे नमः। ॐ ऐं ह्रीं क्लीं चामुण्डाय उच्चे। ॐ कालरात्रि दैवे नमः। ॐ ऐं ह्रीं क्लीं चामुण्डाय उच्चे। ॐ कालरात्रि दैवे नमः। ॐ ऐं ह्रीं क्लीं चामुण्डाय उच्चे। ॐ कालरात्रि दैवे नमः। ॐ ऐं ह्रीं क्लीं चामुण्डाय उच्चे। ॐ कालरात्रि दैवे नमः। ॐ ऐं ह्रीं क्लीं चामुण्डाय उच्चे। ॐ कालरात्रि दैवे नमः। ॐ ऐं ह्रीं क्लीं चामुण्डाय उच्चे। ॐ कालरात्रि दैवे नमः। ॐ ऐं ह्रीं क्लीं चामुण्डाय उच्चे। ॐ कालरात्रि दैवे नमः। ॐ ऐं ह्रीं क्लीं चामुण्डाय उच्चे। ॐ कालरात्रि दैवे नमः। ॐ ऐं ह्रीं क्लीं चामुण्डाय उच्चे। ॐ कालरात्रि दैवे नमः। ॐ ऐं ह्रीं क्लीं चामुण्डाय उच्चे। ॐ कालरात्रि दैवे नमः। ॐ ऐं ह्रीं क्लीं चामुण्डाय उच्चे। ॐ कालरात्रि दैवे नमः। ॐ ऐं ह्रीं क्लीं चामुण्डाय उच्चे। ॐ कालरात्रि दैवे नमः। ॐ ऐं ह्रीं क्लीं चामुण्डाय विच्चे। ॐ कालरात्रि दैवे नमः। ॐ ऐं ह्रीं क्लीं चामुण्डाय विच्चे। ॐ कालरात्रि दैवे नमः। ॐ ऐं ह्रीं क्लीं चामुण्डाय विच्चे। ॐ कालरात्रि दैवे नमः। ॐ ऐं ह्रीं क्लीं चामुण्डाय विच्चे। ॐ कालरात्रि दैवे नमः। ॐ ऐं ह्रीं क्लीं चामुण्डाय विच्चे। ॐ कालरात्रि दैवे नमः। ॐ ऐं ह्रीं क्लीं चामुण्डाय विच्चे। ॐ कालरात्रि दैवे नमः। ॐ ऐं ह्रीं क्लीं चामुण्डाय विच्चे। ॐ कालरात्रि दैवे नमः। ॐ ऐं ह्रीं क्लीं चामुण्डाय विच्चे। ॐ कालरात्रि दैवे नमः। ॐ ऐं ह्रीं क्लीं चामुण्डाय विच्चे। ॐ कालरात्रि दैवे नमः। ॐ ऐं ह्रीं क्लीं चामुण्डाय विच्चे। ॐ कालरात्रि दैवे नमः। ॐ ऐं ह्रीं क्लीं चामुण्डाय विच्चे। ॐ कालरात्रि दैवे नमः। ॐ ऐं ह्रीं क्लीं चामुण्डाय विच्चे। ॐ कालरात्रि दैवे नमः। ॐ ऐं ह्रीं क्लीं चामुण्डाय विच्चे। ॐ कालरात्रि दैवे नमः। ॐ ऐं ह्रीं क्लीं चामुण्डाय विच्चे। ॐ कालरात्रि दैवे नमः। ॐ ऐं ह्रीं क्लीं चामुण्डाय विच्चे। ॐ कालरात्रि दैवे नमः। ॐ ऐं ह्रीं क्लीं चामुण्डाय विच्चे। ॐ कालरात्रि दैवे नमः। ॐ ऐं ह्रीं क्लीं चामुण्डाय विच्चे। ॐ कालरात्रि दैवे नमः। ॐ ऐं ह्रीं क्लीं चामुण्डाय विच्चे। ॐ कालरात्रि दैवे नमः। ॐ ऐं ह्रीं क्लीं चामुण्डाय विच्चे। ॐ कालरात्रि दैवे नमः। ॐ ऐं ह्रीं क्लीं चामुण्डाय विच्चे। ॐ कालरात्रि दैवे नमः। ॐ ऐं ह्रीं क्लीं चामुण्डाय विच्चे। ॐ कालरात्रि दैवे नमः। ॐ ऐं ह्रीं क्लीं चामुण्डाय विच्चे। ॐ कालरात्रि दैवे नमः। ॐ ऐं ह्रीं क्लीं चामुण्डाय विच्चे। ॐ कालरात्रि दैवे नमः। ॐ ऐं ह्रीं क्लीं चामुण्डाय विच्चे। ॐ कालरात्रि दैवे नमः। ॐ ऐं ह्रीं क्लीं चामुण्डाय विच्चे। ॐ कालरात्रि दैवे नमः। ॐ ऐं ह्रीं क्लीं चामुण्डाय विच्चे। ॐ कालरात्रि दैवे नमः। ॐ ऐं ह्रीं क्लीं चामुण्डाय विच्चे। ॐ कालरात्रि दैवे नमः। ॐ ऐं ह्रीं क्लीं चामुण्डाय विच्चे। ॐ कालरात्रि दैवे नमः। ॐ ऐं ह्रीं क्लीं चामुण्डाय विच्चे। ॐ कालरात्रि दैवे नमः। ॐ ऐं ह्रीं क्लीं चामुण्डाय विच्चे। ॐ कालरात्रि दैवे नमः। ॐ ऐं ह्रीं क्लीं चामुण्डाय विच्चे। ॐ कालरात्रि दैवे नमः। ॐ ऐं ह्रीं क्लीं चामुण्डाय विच्चे। ॐ कालरात्रि दैवे नमः। ॐ ऐं ह्रीं क्लीं चामुण्डाय विच्चे। ॐ कालरात्रि दैवे नमः। ॐ ऐं ह्रीं क्लीं चामुण्डाय विच्चे। ॐ कालरात्रि दैवे नमः। ॐ ऐं ह्रीं क्लीं चामुण्डाय विच्चे। ॐ कालरात्रि दैवे नमः। ॐ ऐं ह्रीं क्लीं चामुण्डाय विच्चे। ॐ कालरात्रि दैवे नमः। ॐ ऐं ह्रीं क्लीं चामुण्डाय विच्चे। ॐ कालरात्रि दैवे नमः। ॐ ऐं ह्रीं क्लीं चामुण्डाय विच्चे। ॐ कालरात्रि दैवे नमः। ॐ ऐं ह्रीं क्लीं चामुण्डाय विच्चे। ॐ कालरात्रि दैवे नमः। ॐ ऐं ह्रीं क्लीं चामुण्डाय विच्चे। ॐ कालरात्रि दैवे नमः। ॐ ऐं ह्रीं क्लीं चामुण्डाय विच्चे। ॐ कालरात्रि दैवे नमः। ॐ ऐं ह्रीं क्लीं चामुण्डाय विच्चे। ॐ कालरात्रि दैवे नमः। ॐ ऐं ह्रीं क्लीं चामुण्डाय विच्चे। ॐ कालरात्रि दैवे नमः। ॐ ऐं ह्रीं क्लीं चामुण्डाय विच्चे। ॐ कालरात्रि दैवे नमः। ॐ ऐं ह्रीं क्लीं चामुण्डाय विच्चे। ॐ कालरात्रि दैवे नमः। ॐ ऐं ह्रीं क्लीं चामुण्डाय विच्चे। ॐ कालरात्रि दैवे नमः। ॐ ऐं ह्रीं क्लीं चामुण्डाय विच्चे। ॐ कालरात्री दैवे नमः। ॐ ऐं ह्रीं क्लीं चामुण्डाय विच्चे। ॐ कालरात्री दैवे नमः। ॐ ऐं ह्रीं क्लीं चामुण्डाय विच्चे। ॐ कालरात्री दैवे नमः। ॐ ऐं ह्रीं क्लीं चामुण्डाय विच्चे। ॐ कालरात्री दैवे नमः। ॐ ऐं ह्रीं क्लीं चामुण्डाय विच्चे। ॐ कालरात्री दैवे नमः। ॐ ऐं ह्रीं क्लीं चामुण्डाय विच्चे। ॐ कालरात्री दैवे नमः। ॐ ऐं ह्रीं क्लीं चामुण्डाय विच्चे। ॐ कालरात्री दैवे नमः। ॐ ऐं ह्रीं क्लीं चामुण्डाय विच्चे। ॐ कालरात्री दैवे नमः। ॐ ऐं ह्रीं क्लीं चामुण्डाय विच्चे। ॐ कालरात्री दैवे नमः। ॐ ऐं ह्रीं क्लीं चामुण्डाय विच्चे। ॐ कालरात्री दैवे नमः। ॐ ऐं ह्रीं क्लीं चामुण्डाय विच्चे। ॐ कालरात्री दैवे नमः। ॐ ऐं ह्रीं क्लीं चामुण्डाय विच्चे। ॐ कालरात्री दैवे नमः। ॐ ऐं ह्रीं क्लीं चामुण्डाय विच्चे। ॐ कालरात्री दैवे नमः। ॐ ऐं ह्रीं क्लीं चामुण्डाय विच्चे। ॐ कालरात्री दैवे नमः। ॐ ऐं ह्रीं क्लीं चामुण्डाय विच्चे। ॐ कालरात्री दैवे नमः। ॐ ऐं ह्रीं क्लीं चामुण्डाय विच्चे। ॐ कालरात्री दैवे नमः। ॐ ऐं ह्रीं क्लीं चामुण्डाय विच्चे। ॐ कालरात्री दैवे नमः। ॐ ऐं ह्रीं क्लीं चामुण्डाय विच्चे। ॐ कालरात्री दैवे नमः। ॐ ऐं ह्रीं क्लीं चामुण्डाय विच्चे। ॐ कालरात्री दैवे नमः। ॐ ऐं ह्रीं क्लीं चामुण्डाय विच्चे। ॐ कालरात्री दैवे नमः। ॐ ऐं ह्रीं क्लीं चामुण्डाय विच्चे। ॐ कालरात्री दैवे नमः। ॐ ऐं ह्रीं क्लीं चामुण्डाय विच्चे। ॐ कालरात्री दैवे नमः। ॐ ऐं ह्रीं क्लीं चामुण्डाय विच्चे। ॐ कालरात्री दैवे नमः। ॐ ऐं ह्रीं क्लीं चामुण्डाय विच्चे। ॐ कालरात्री दैवे नमः। ॐ ऐं ह्रीं क्लीं चामुण्डाय विच्चे। ॐ कालरात्री दैवे नमः। ॐ ऐं ह्रीं क्लीं चामुण्डाय विच्चे। ॐ कालरात्री दैवे नमः। ॐ ऐं ह्रीं क्लीं चामुण्डाय विच्चे। ॐ कालरात्री दैवे नमः। ॐ ऐं ह्रीं क्लीं चामुण्डाय विच्चे। ॐ कालरात्री दैवे नमः। ॐ ऐं ह्रीं क्लीं चामुण्डाय विच्चे। ॐ कालरात्री दैवे नमः। ॐ ऐं ह्रीं क्लीं चामुण्डाय विच्चे। ॐ कालरात्री दैवे नमः। ॐ ऐं ह्रीं क्लीं चामुण्डाय विच्चे। ॐ कालरात्री दैवे नमः। ॐ ऐं ह्रीं क्लीं चामुण्डाय विच्चे। ॐ कालरात्री दैवे नमः। ॐ ऐं ह्रीं क्लीं चामुण्डाय विच्चे। ॐ कालरात्री दैवे नमः। ॐ ऐं ह्रीं क्लीं चामुण्डाय विच्चे। ॐ कालरात्री दैवे नमः। ॐ ऐं ह्रीं क्लीं चामुण्डाय विच्चे। ॐ कालरात्री दैवे नमः। ॐ ऐं ह्रीं क्लीं चामुण्डाय विच्चे। ॐ कालरात्री दैवे नमः। ॐ ऐं ह्रीं क्लीं चामुण्डाय विच्चे। ॐ कालरात्री दैवे नमः। ॐ ऐं ह्रीं क्लीं चामुण्डाय विच्चे। ॐ कालरात्री दैवे नमः। ॐ ऐं ह्रीं क्लीं चामुण्डाय विच्चे। ॐ कालरात्री दैवे नमः। ॐ ऐं ह्रीं क्लीं चामुण्डाय विच्चे। ॐ कालरात्री दैवे नमः। ॐ ऐं ह्रीं क्लीं चामुण्डाय विच्चे। ॐ कालरात्री दैवे नमः। ॐ ऐं ह्रीं क्लीं चामुण्डाय विच्चे। ॐ कालरात्री दैवे नमः। ॐ ऐं ह्रीं क्लीं चामुण्डाय विच्चे। ॐ कालरात्री दैवे नमः। ॐ ऐं ह्रीं क्लीं चामुण्डाय विच्चे। ॐ कालरात्री दैवे नमः। ॐ ऐं ह्रीं क्लीं चामुण्डाय विच्चे। ॐ कालरात्री दैवे नमः। ॐ ऐं ह्रीं क्लीं चामुण्डाय विच्चे। ॐ कालरात्री दैवे नमः। ॐ ऐं ह्रीं क्लीं चामुण्डाय उच्चे। ॐ कालरात्री दैवे नमः। ॐ ऐं ह्रीं क्लीं चामुण्डाय उच्चे। ॐ कालरात्री दैवे नमः। ॐ ऐं ह्रीं क्लीं चामुण्डाय उच्चे। ॐ कालरात्री दैवे नमः। ॐ ऐं ह्रीं क्लीं चामुण्डाय उच्चे। ॐ कालरात्री दैवे नमः। ॐ ऐं ह्रीं क्लीं चामुण्डाय उच्चे। ॐ कालरात्री दैवे नमः। ॐ ऐं ह्रीं क्लीं चामुण्डाय उच्चे। ॐ कालरात्री दैवे नमः। ॐ ऐं ह्रीं क्लीं चामुण्डाय उच्चे। ॐ कालरात्री दैवे नमः। ॐ ऐं ह्रीं क्लीं चामुण्डाय उच्चे। ॐ कालरात्री दैवे नमः। ॐ ऐं ह्रीं क्लीं चामुण्डाय उच्चे। ॐ कालरात्री दैवे नमः। ॐ ऐं ह्रीं क्लीं चामुण्डाय उच्चे। ॐ कालरात्री दैवे नमः। ॐ ऐं ह्रीं क्लीं चामुण्डाय उच्चे। ॐ कालरात्री दैवे नमः। ॐ ऐं ह्रीं क्लीं चामुण्डाय उच्चे। ॐ कालरात्री दैवे नमः। ॐ ऐं ह्रीं क्लीं चामुण्डाय उच्चे। ॐ कालरात्री दैवे नमः। ॐ ऐं ह्रीं क्लीं चामुण्डाय उच्चे। ॐ कालरात्री दैवे नमः। ॐ ऐं ह्रीं क्लीं चामुण्डाय उच्चे। ॐ कालरात्री दैवे नमः। ॐ ऐं ह्रीं क्लीं चामुण्डाय उच्चे। ॐ कालरात्री दैवे नमः। ॐ ऐं ह्रीं क्लीं चामुण्डाय उच्चे। ॐ कालरात्री दैवे नमः। ॐ ऐं ह्रीं क्लीं चामुण्डाय उच्चे। ॐ कालरात्री दैवे नमः। ॐ ऐं ह्रीं क्लीं चामुण्डाय उच्चे। ॐ कालरात्री दैवे नमः। ॐ ऐं ह्रीं क्लीं चामुण्डाय उच्चे। ॐ कालरात्री दैवे नमः। ॐ ऐं ह्रीं क्लीं चामुण्डाय उच्चे। ॐ कालरात्री दैवे नमः। ॐ ऐं ह्रीं क्लीं चामुण्डाय उच्चे। ॐ कालरात्री दैवे नमः। ॐ ऐं ह्रीं क्लीं चामुण्डाय उच्चे। ॐ कालरात्री दैवे नमः। ॐ ऐं ह्रीं क्लीं चामुण्डाय उच्चे। ॐ कालरात्री दैवे नमः। ॐ ऐं ह्रीं क्लीं चामुण्डाय उच्चे। ॐ कालरात्री दैवे नमः। ॐ ऐं ह्रीं क्लीं चामुण्डाय उच्चे। ॐ कालरात्री दैवे नमः। ॐ ऐं ह्रीं क्लीं चामुण्डाय उच्चे। ॐ कालरात्री दैवे नमः। ॐ ऐं ह्रीं क्लीं चामुण्डाय उच्चे। ॐ कालरात्री दैवे नमः। ॐ ऐं ह्रीं क्लीं चामुण्डाय उच्चे। ॐ कालरात्री दैवे नमः। ॐ ऐं ह्रीं क्लीं चामुण्डाय उच्चे। ॐ कालरात्री दैवे नमः। ॐ ऐं ह्रीं क्लीं चामुण्डाय उच्चे। ॐ कालरात्री दैवे नमः। ॐ ऐं ह्रीं क्लीं चामुण्डाय उच्चे। ॐ कालरात्री दैवे नमः।